ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇಂದು ಮಾಘ ಮಾಸದ ಶನಿವಾರ. ಮಾಘ ಮಾಸ ಮತ್ತು ಶನಿವಾರವೆರಡು ಶ್ರೀ ಮಹಾವಿಷ್ಣು ದೇವರ ಮಾಸ ಮತ್ತು ದಿನ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಎಲ್ಲೂ ಸಿಗದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಹಾವಿಷ್ಣು ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಈ ಮಂತ್ರವು ನಮಗೆ ಕಾಂಚೀಪೂರ್ಣ ಚರಿತಂ ಅನ್ನುವ ಗ್ರಂಥದಲ್ಲಿ ಸಿಗುತ್ತದೆ. ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ತಲಾ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಮೃತ್ಯು ಸಮಾನ ಕಷ್ಟಗಳು ಕೂಡ ಪರಿಹಾರವಾಗುತ್ತವೆ, ಪಾಪಕರ್ಮಗಳು ಸಂಪೂರ್ಣವಾಗಿ ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ಶ್ರೀ ಮಹಾವಿಷ್ಣು ದೇವರ ಅಪಾರ ಆಶೀರ್ವಾದ ದೊರೆಯುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ರಕ್ತಶುದ್ಧಿಗಾಗಿ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ. ಒಂದು ತುಂಡು ಹಾಗಲಕಾಯಿಯನ್ನು ತೆಗೆದುಕೊಂಡು ಅದನ್ನು ಸಣ್ಣದಾಗಿ ಕಟ್ ಮಾಡಿ ಒಂದು ಲೋಟ ನೀರಿಗೆ ಹಾಕಿ ಚೆನ್ನಾಗಿ ಬಿಸಿ ಮಾಡಿ ಕಷಾಯವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ. ಈ ಕಷಾಯವನ್ನು ವಾರಕ್ಕೆ ಒಂದು ಬಾರಿ ಅಥವಾ ಎರಡು ಬಾರಿ ಸೇವಿಸಿದರೆ ರಕ್ತ ಶುದ್ಧಿಯಾಗುತ್ತದೆ. ರಕ್ತಶುದ್ಧಿಯ ಜೊತೆಗೆ ಈ ಕಷಾಯವು ಮುಟ್ಟಿನ ದೋಷಗಳ ನಿವಾರಣೆಗೂ ಸಹಾಯ ಮಾಡುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ "ಓಂ ಮಹಾವಿಷ್ಣವೇ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಬಂಧುಗಳೇ, ಮಂತ್ರ ಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ನಮಸ್ತೆ ಹಸ್ತಿಶೈಲೇಶ ಶ್ರೀಮನ್ನಂಬುಜಲೋಚನ, ಶರಣಂ ತ್ವಾಂ ಪ್ರಪನ್ನೋಸ್ಮಿ ಪ್ರಣತಾರ್ತಿಹರಾಚ್ಯುತ. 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 नमस्ते हस्तिशैलेशा श्रीमन्नम्बुजलोचना शरणं त्वां प्रपन्नोऽस्मि प्रणतार्तिहराच्युता। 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 नमस्ते हस्तिशैलेशा श्रीमन्नम्बुजलोचना शरणं त्वां प्रपन्नोऽस्मि प्रणतार्तिहराच्युता।